आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविम्। कामाक्ष्या मृदुलस्मितांशुलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम्। महिम्नः पन्थानं मदनपरिपन्थिप्रणयिनी प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कतमः। तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधिषु जल्पाकयति माम्। गलग्राही पौरन्दरपुरवनी पल्लवरुचां धृतप्राथम्यानाम् अरुणमहसामादिमगुरुः। समिन्धे बन्धूकस्तबकसह युद्ध्वा दिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानामरुणिमा। मराळीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकरसुरोद्यानतरवे। तमस्काण्डप्रौढिप्रकटनतिरस्कारपटवे जनोऽयं कामाक्ष्याः चरणनलिनाय स्पृहयते। वहन्ती सैन्दूरीं सरणिमवनं रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा। त्रयी सीमन्तिन्याः स्तनतटनिचोलारुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तिर्विजयते। प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडा वियति गृहमेधीहिमकरः। ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्याः हृदयमपतन्द्रं विहरताम्। ययोः पीठायन्ते विबुधमुकुटीनां पटलिका ययोः सौधायन्ते स्वयमुदयभाजो भणितयः। ययोः दासायन्ते सरसिजभवाद्याश्चरणयोः तयोर्मे कामाक्ष्याः दिनमनुवरीवर्तु हृदयम्। नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ती लौहित्यं नखकिरणचन्द्रार्धखचिता। कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी स्फुरन्ती कामाक्ष्याः चरणरुचिसन्ध्या विजयते। विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनी स्मेरवदने। वयस्येव प्रौढा शिथिलयति या प्रेमकलह प्ररोहं कामाक्ष्याः चरणयुगली सा विजयते। सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणि ज्योतिररुणैः। भृतं कान्त्यम्भोभिः विसृमरमरन्दैः सरसिजैः विधत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीम्। रजः संसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम्। अलभ्यं मन्दानां दधदपि सदा मन्दगतितां विधत्ते कामाक्ष्याः चरणयुगमाश्चर्यलहरीम्। जटालां मञ्जीरस्फुरदरुणरत्नांशुनिकरैः निषीदन्ती मध्ये नखरुचिझरी गाङ्गपयसाम्। जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं तपश्चर्यां धत्ते तव चरणपाथोजयुगळी। तुलाकोटिद्वन्द्वक्वणितभणिता भीतिवचसोः विनम्रं कामाक्षी विसृमरमः पाटलितयोः। क्षणं विन्यासेन क्षपिततमसोर्मे ललितयोः पुनीयान्मूर्धानं पुरहरपुरन्ध्री चरणयोः। भवानि द्रुह्येतां भवनिबिडितेभ्यो मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणौ। ययोर्लाक्ष्या बिन्दुः स्फुरणधरणाद्धूर्जटिजटा कुटीराशोणाङ्कं वहति वपुरेणाङ्ककणिका। पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणाः परशिवे। कणं लब्धुं येषां निजशिरसि कामाक्षि विवशा वलन्तो व्यातन्वन्ति अहमहमिकां माधवमुखाः। बलाकामालाभिः नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले। स्फुरन्तः कामाक्षि स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपाथोजकिरणाः। सरागः सद्वेषः प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकम्। कथं कारं मातः कथय पदपद्मः तव सतां नतानां कामाक्षिः प्रकटयति कैवल्यसरणिम्। जपालक्ष्मीशोणो जनितपरमज्ञाननളിनी विकासव्यासङ्गो विफलितजगज्जाड्यगरिमा। मनःपूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः। नमस्कुर्मः प्रेङ्खन् मणिकटकनीलोत्पलमहः पयोधौ रिङ्खद्भिः नखकिरणफेनैर्धवलिते। स्फुटं कुर्वाणाय प्रबलजलदौर्वानलशिखा वितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः। शिवे पाशायेताम् अलघुनितमः कूपकुहरे दिनाधीशायेतां मम हृदयपाथोजविपिने। नभोमासायेतां सरसकवितारीतिसरिति त्वदीयौ कामाक्षि प्रसृतकिरणौ देवि चरणौ। निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैः अथरमिव रम्यैर्द्विजगणैः। शिवे वक्षो जन्मद्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणम्। नमस्या संसज्जन् नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्खोलत् कुरलकुलकाला हि शबले। नखच्छाया दुग्धोदधिपयसि ते वैद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्जसुषमा। कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्थि प्रियतमे। क्षणात्ते कामाक्षि त्रिभुवनपरीतापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसम्। ययोः सान्ध्यं रोचिः सततमरुणिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिम्। ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं मृदिं नः कामाक्ष्या मनसि चरणौ तौ तनुमहे। जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ। गवेष्यं कामाक्षि ध्रुवमकृतकानां गिरिसुते गिरामैदं पर्यं तव चरणपद्मं विजयते। कृतस्नानं शास्त्रामृतसरसि कामाक्षि नितरां दधानं वैशद्यं कलितरसमानन्दसुधया। अलङ्कारं भूमेः मुनिजनमनः चिन्मयमहा पयोधेरन्तस्थं तव चरणरत्नं मृगयते। मनोगेहे मोहोद्भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः। विधत्तां कामाक्षि प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते। कवीनां चेतोवत् नखररुचिसम्पर्कि विबुधस्रवन्ती स्रोतोवत् पटुमुखरितं हंसकरवैः। दिनारम्भश्रीवत् नियतमरुणच्छाय सुभगं मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगम्। सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमुकुटैः तटैर्नीहाराद्रेः अधिकमणुना योगिमनसा। विभिन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षी प्रकटयति ते पादयुगलम्। पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभमविभूतैः सचकितैः। प्रवालैरम्भोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः। चिरादृश्याहंसैः कथमपि सदा हंससुलभं निरस्यन्ती जाड्यं नियतजडमध्यैकशरणम्। अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगली। सुराणामानन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिः विसृमरतमः खण्डनतया। पयोजश्रीद्वेषव्रतरततया त्वच्चरणयोः विलासः कामाक्षी प्रकटयति नैषाकरदशाम्। सितिं नाकान्तीनां नखरजनुषां पादनलिनच्छवीनां शोणिम्ना तव जननि कामाक्षि नमने। लभन्ते मन्दारग्रथितनवबन्धूककुसुम स्रजां सामीचीन्यं सुरपुरपुरन्ध्रीकचभराः। स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रं दरमपि च लेखात्मकतया। श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते। नखश्रीसन्नद्धस्तबकनिचितस्वैश्च किरणैः पिशङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः। सतां गम्यः शङ्के सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये। वषट्कुर्वन्माञ्जीरजकलकलैः कर्मलहरी हवींषि प्रोद्दण्डं ज्वलति परमज्ञानदहने। महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातः तव चरणयज्वा गिरिसुते। महामन्त्रं किञ्चिन्मणिकटकनादैर्मृदुजपन् क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः। नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम्। उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षि प्रकटमनुरागं विदधति। सितेनाच्छाद्याङ्गं नखरुचिपटेनाङ्घ्रियुगळी पुरन्ध्रीते मातः स्वयमभिसरत्येव हृदयम्। दिनारम्भः सम्पत्नलिनविपिनानामभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः। प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पादस्मरणमहिमा शैलतनये। धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकम्। मुमुक्षूणां मार्गप्रथनपटुकामाक्षि पदवीं पदं ते पातङ्गीं परिकलयते पर्वतसुते। शनैस्तीर्त्वा मोहाम्बुधिमथ समारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं। लभन्ते निःश्रेणीमिव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमथनसीमन्तिनि जनाः। प्रचण्डार्तिक्षोभप्रमथनकृते प्रातिभसरित्प्रवाहप्रोद्दण्डी करणजलदाय प्रणमताम्। प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणप्रसादोन्मुख्याय स्पृहयति जनोऽयं जननिते। मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणतिदरिद्राणसुषमा। गुणोत्कर्षान्माञ्जीरजा कलकलैस्तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगली। जगद्रक्षादक्षा जलजरुचिशिक्षापटुतरा समैर्नम्या रम्या सततमभिगम्या बुधजनैः। द्वयी लीलालोला श्रुतिषु सुरपालादिमुकुटी तटी सीमाधामा तव जननि कामाक्षि पदयोः। गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ। नखैस्मेरौ सारौ निगमवचसां खण्डितभवग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये। अविश्रान्तं पङ्कं यदपि कलयन्यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलम्। तुलाकोटिद्वन्द्वं दधदपि च गच्छन्न तुलतां गिरां मार्गं पादो गिरिवरसुते लङ्घयति ते। प्रवाळं सव्रीडं विपिनविवरे वेपयति या स्फुरल्लीलं बाला तपमधिकबालं वदति या। रुचिं सान्ध्यां वन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी। किरञ्ज्योत्स्नारीतिं नखमुखरुचाहं समनसां वितन्वानः प्रीतिं विकचतरुणाम्भोरुहरुचिः। प्रकाशश्रीपादस्तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूडप्रियतमे। नखाङ्कुरस्मेरद्युतिविमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतममलमास्वाद्य नियतम्। उदं चन्मञ्जीरस्फुरणमणिदीपे मम मनो मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरताम्। भवाम्बोधौ नौकां जडिमविपिने पावकशिखाम् अमर्त्येन्द्रादीनाम् अधिमुकुटमुत्तं सकलिकाम्। जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्याः मनसि कलये पादयुगळीम्। परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमतां मनोज्ञः त्वत्पादो मणिमुकुरमुद्रां कलयते। यदीयां कामाक्षि प्रकृतिमसृणा शोदकदशां विधातुं चेष्टन्ते बलरिपुवधूटीकचभराः। अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तः प्रौढं नखरुचिसटालीं प्रकटयन्। प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः। पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्य शनकैः। नखश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगळी चाटुरचनाः। सरोजं निन्दन्ती नखकिरणकर्पूरशिशिरा निषिक्ताम्बुजाक्षी क्षिप्ता मारारेः मुकुटशशिरेखा हिमजलैः स्फुरन्ती कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगळी। नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत् संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरहर मनोमोहनजपः पटीयान्नः पायात् पदनलिनमञ्जीरनिनदः। वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरं दृशानानन्द्यं ते नളിनभवनारायणमुखाः। प्रणामोद्यद्बृन्दारकमुकुटमन्दारकलिका विलोलल्लोलम्बप्रकरमयधूमप्रचुरिमा प्रदीप्तः पादाब्जद्युतिवितति पाटल्यलहरी कृशानुः कामाक्ष्या मम दहतु संसारविपिनम्। वलक्ष्यश्रीवृक्षाधिपशिशुसदृक्षैः तव नखैः जिघृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षपितभवसंक्षोभगरिमा वचो वैचक्षण्यं चरणयुगळी पक्ष्मलयतात्। समन्तात् कामाक्षि क्षततिमिरसन्तानसुभगान् अनन्ताभिर्भाभिः दिनमनुदिगन्तान् विरचयन् अहन्तायाहन्ता मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्तामणिरसौ। दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन्। गतौ मन्दो गङ्गाधरमहिषि कामाक्षि भजतां तमः केतुर्मातः तव चरणपद्मो विजयते। नयन्तीं दासत्वं नളിनभवमुख्यानसुलभप्रदानाद्दीनानाम् अमरतरुदौर्भाग्यजननीं जगज्जन्मक्षेमक्षयविधिषु कामाक्षि पदयोः धुरीणामीष्टे कः तव भणितुमाहो पुरुषिकाम्। जनोऽयं संतप्तो जननि भवचण्डांशुकिरणैः अलब्ध्वैकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पान्थः तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते। जयत्यम्ब श्रीमत्नखकिरणचीनांशुकमयं वितानं बिभ्राणे सुरमुकुटसङ्घट्टमसृणे निजारुण्यक्षौमास्तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्यभवने। प्रतीमः कामाक्षी स्फुरिततरुणादित्यकिरणश्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्राशामापूरयति यदसौ ध्वान्तमखिलं धुनीते दिग्भागान् अपि च महसा पाटलयते। महाभाष्यव्याख्या पटुशयनमारोपयति वा स्मरव्यापारेर्ष्या पिशुननिटिलं कारयति वा। द्विरेफाणामध्यासयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा। विवेकाम्भस्रोतः स्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहलसङ्कर्षणवशात्। सतां चेतक्षेत्रे वपति तव कामाक्षि चरणो महासंवित्सस्य प्रकरवरबीजं गिरिसुते। दधानो मन्दारस्तबकपरिपाटीं नखरुचा वहन् दीप्तां शोणाङ्गुलिपटलचाम्पेयकलिकाम्। अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणो विकासी वासन्तः समयैव ते शर्वदयिते। नखांशु प्राचुर्यप्रसृमरमराळालिधवळः स्फुरन्मञ्जीरोद्यन् मरकतमः शैवलयुतः। भवत्याः कामाक्षी स्फुटचरणपाटल्यकपटो नदशोणाभिख्यो नगपतितनूजे विजयते। धुनानं पङ्कौघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदधदपराधीनमनिशम्। नखेन्दुज्योत्स्नाभिः विशदरुचि कामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम्। करीन्द्राय द्रुह्यत्यलसगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते। पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते। निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्या रुचिरचलराजन्यतनये। असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम्। उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ मराळानां शङ्के मसृणगतिलालित्यसरणौ। अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधति कामाक्षि कुतुकम्। दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजाधीशश्लाघा विधिषु विदधद्भिर्मुकुलताम्। रजोमिश्रैः पद्मैः नियतमपि कामाक्षि पदयोः विरोधस्ते युक्तो विषमशरवैरिप्रियतमे। कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नळिनमसृणौ शोणकिरणौ। मुनीन्द्राणामन्तःकरणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ। परस्मात् सर्वस्मात् अपि च परयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः। निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः। निरस्तप्रोन्मीलन्नളിनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिम्ना शोणिम्ना भगवति दधाते सदृशताम्। वने पूर्वस्येच्छा सततमवने किं तु जगतां परस्येत्थं भेदः स्फुरति हृदि कामाक्षि सुधियाम्। कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान्। प्रकृत्या ते शोणच्छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मांसलयते। चलतृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिववामाक्षि परवान्। तितीर्षुः कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते। विशुष्यन्त्यां प्रज्ञा सरिति दुरितग्रीष्मसमयप्रभावेण क्षीणे सति मम मनः केकिनिशुचा। त्वदीयः कामाक्षि स्फुरितचरणाम्भोदमहिमा न भोमासाटोपं नगपतिसुते किं न कुरुते। विनम्राणां चेतो भवनवलभीसीम्नि चरणप्रदीपे प्राकाश्यं दधति तव निर्धूततमसि। असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरी विघूर्णन्ती शान्तिं शलभपरिपाटीव भजते। विराजन्ती शुक्तिः नखकिरणमुक्तामणिततेः विपत्पाथोराशौ तरिरपि नराणां प्रणमताम्। त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भववने मुनीनां ज्ञानाग्नेः अरणिरयमङ्घ्रिर्विजयते। समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्चीकलरवैः। भवत्या भिन्दानो भवगिरिकुलं जृम्भिततमो बलद्रोही मातः चरणपुरुहूतो विजयते। वसन्तं भक्तानामपि मनसि नित्यं परिलसत् घनच्छायापूर्णं शुचिमपि नृणां तापशमनम्। नखेन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम्। कवीन्द्राणां नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापारप्रकटनकला कौशलनिधिः। अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्यः कामाक्ष्याः चरणपरमेष्ठी विजयते। भवत्याः कामाक्षि स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः। नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते। तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत्। जितानां कामाक्षि द्वितयमपि युक्तं परिभवे। विदेशी वासो वा शरणगमनं वा निजरिपोः। गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षर्कज्योतिः शमितममता बन्धतमसः। यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः। जडानामप्यम्बस्मरणसमये त्वच्चरणयोः भ्रमन्मन्थक्ष्माभृत् घुमघुमितसिन्धुप्रतिभटाः। प्रसन्नाः कामाक्षि प्रसभमधरस्पन्दनकराः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः। वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केळिगमने। भवस्यैवानन्दं विदधदपि कामाक्षि चरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते। यदत्यन्तं तां यत्यलसगतिवार्तास्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलं ते पदयुगम्। किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते। मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चारसुभगा। मनोज्ञा कामाक्षि प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगळी नर्तकवधूः। परिष्कुर्वन्मातः पशुपतिकपर्दं चरणराट् पराचां हृत्पद्मं परमभणितीनां च मकुटम्। भवाख्ये पाथोधौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितपाथोजमहिमा। प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमताम्। स्वसङ्गात् कङ्केळिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्तां सुरभिरिति पादो गिरिसुते। महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशम्। सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते। सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे। कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धीथाः तव पदयुगी पञ्जरपुटे। धुनानं कामाक्षी स्मरणलवमात्रेण जडिमज्वरप्रौढिं गूढस्थितिनिगमनैकुञ्जकुहरे। अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तः तव चरणसिद्धौषधमिदम्। रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नखरुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नളിनमृदुलाभ्यां गिरिसुते। सुरागे राकेन्दुप्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमधनजनानां परिषदा मनोभृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहर वामाक्षि रमताम्। शिवे संविद्रूपे शशिशकलचूडप्रियतमे शनैर्गत्या जितसुरवरेभे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगले सदा बद्धुं चित्तप्रमदकरियूथं दृढतरम्। यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः। मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः। यदीये सम्पर्के धृतरसमरन्दा कवयतां परीपाकं धत्ते परिमळवती सूक्तिनളിनी। पुरामारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां सत्यां त्वयि तु हिनशैलेन्द्रतनये। अतस्ते कामाक्षि स्फुरतु तरसा कालसमये समायाते मातर्मम मनसि पादाब्जयुगलम्। पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिबृढे। जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम्। इदं यः कामाक्ष्याः चरणनളിनस्तोत्रशतकं जपेन्नित्यं भक्त्या निखिलजगदाह्लादजनकम्। स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया।